सच्चिदानन्दं वन्देऽहं योऽखिलं जगत् चरीकर्ति वरीभर्ति सञ्जरीहर्ति लीलया मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। तर्हि अस्माभिः पूर्वस्मिन् वर्गे अन्योन्याश्रय दोष विषये पठितमासीत्। हलन्त्यम् अथ च आदिरन्तेन सहेता इत्यनयोः सूत्रयोः मध्ये अन्योन्याश्रय दोषः अस्ति। हलन्त्यम् इत्यस्य अर्थः अस्माभिः प्रोच्यते उपदेशे अन्त्यं हल इति स्यात्। किमुच्यते? हलन्त्यम् उपदेशे अन्त्यं हल इति स्यात्। आदिरन्तेन सहेता इत्यस्य अर्थः भवति अन्तेन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। उपदेशे अन्त्यं हल इति स्यात्। पुनः आदिरन्तेन सहेता इत्यस्य अर्थः भवति अन्त्येन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अस्मिन् सूत्रे हलन्त्यम् इत्यस्मिन् सूत्रे हल शब्दः अस्ति। अयं शब्दः पाणिनि व्याकरणस्य पारिभाषिकः शब्दः अस्ति। यथा पाणिनीय व्याकरणस्य कस्मिंश्चित् सूत्रे यदि गुणपदम् आगच्छति आद्गुणः मिदेर्गुणः इत्यादि, तर्हि तत्र गुणपदस्य कः अर्थः इति पाणिनीयसूत्रेणैव ज्ञातुं शक्यते। अदेङ्गुणः इति सूत्रेण ज्ञातुं शक्यते। शब्दकोशं दृष्ट्वा अथवा अन्येन केनचित् उपायेन ज्ञातुं न शक्यते। यथा गुणशब्दः अस्ति, गुणशब्दः व्याकरणशास्त्रे अपि अस्ति, सांख्यशास्त्रे अपि अस्ति, न्यायशास्त्रे अपि अस्ति, मीमांसायाम् अपि अस्ति, वेदान्ते अपि अस्ति। न्यायशास्त्रे गुणपदेन कस्य ग्रहणं? तर्हि 24 गुणाः। सांख्यशास्त्रे गुणपदेन केषां ग्रहणं? तर्हि त्रयाणां, सत्वं रजः तमः। साहित्यशास्त्रे गुणपदेन केषां ग्रहणं? तर्हि ओजः माधुर्यम् एवं। तस्मात् गुणशब्दः यथा भिन्न भिन्न शास्त्रेषु प्रयुज्यते,
भिन्न भिन्न शास्त्रे तस्य भिन्नः भिन्नः अर्थः अस्ति। तदर्थं यं शास्त्रं पठामः तस्मिन्नेव शास्त्रे तस्य पदस्य का परिभाषा इति अस्माभिः द्रष्टव्यं भवति। अतः हल शब्दः पाणिनीय व्याकरणस्य पारिभाषिकः शब्दः अस्ति। अस्य अर्थः पाणिनीय सूत्रेणैव ज्ञातुं शक्यते, अन्येन उपायेन ज्ञातुं न शक्यते। हल इति एकः प्रत्याहारः अस्ति। अतः येन सूत्रेण प्रत्याहारस्य विवेचनं क्रियते तेनैव सूत्रेण हल पदस्य अर्थः ज्ञातुं शक्यते। प्रत्याहार विधायकं सूत्रं भवति आदिरन्तेन सहेता। अनेन सूत्रेण प्रतिपाद्यते यत् अच् पदस्य कः अर्थः, हल पदस्य कः अर्थः। अतः यदि हल पदस्य ज्ञानम् इष्टं चेत् आदौ आदिरन्तेन सहेता इति सूत्रम् अस्माभिः पठनीयम्। किन्तु एतस्य सूत्रस्य अर्थे इत् इति पदम् आगतमस्ति। इत् पदमपि व्याकरणस्य पारिभाषिकं पदम् अस्ति। अतः यावत् आगच्छतु। अत्र उपविशतु। न लघु नास्ति। तस्मात् आदिरन्तेन सहेता इति सूत्रस्य अर्थज्ञानम् इत् पदस्य अर्थज्ञानं विना न सम्भवति। अतः आदौ इत् पदार्थस्य निरूपणं केन सूत्रेण क्रियते तत् सूत्रं पठनीयम्। इत् पदार्थस्य निरूपणं हलन्त्यम् इति सूत्रेण क्रियते। अतः आदिरन्तेन सहेता इति सूत्रस्य अर्थज्ञानाय आदौ हलन्त्यम् इति सूत्रस्य अर्थज्ञानम् अपेक्षितम्। हलन्त्यम् इति सूत्रस्य अर्थज्ञानाय आदौ आदिरन्तेन सहेता इति सूत्रस्य अर्थज्ञानम् अपेक्षितम्। एवं च परस्पराश्रयत्वम् अस्ति। हलन्त्यम् इति सूत्रम् आदिरन्तेन सहेता इति सूत्राधीनम् अस्ति। आदिरन्तेन सहेता इति सूत्रं च हलन्त्यम् इति सूत्राधीनम् अस्ति। एवं च यत्र परस्पराश्रयत्वं भवति, परस्पराधीनत्वं भवति, तत्र अन्योन्याश्रयः दोषः भवति। अन्योन्याश्रयः दोषः अस्ति चेत् अस्यापि अर्थः न सम्भवति, अस्यापि अर्थः न सम्भवति। तर्हि शास्त्रस्य प्रक्रिया एव अग्रे न गमिष्यति। अतः अन्योन्याश्रयदोषस्य परिहारः कर्तव्यः। अन्योन्याश्रयदोषस्य परिहारः कर्तव्यः। अन्योन्याश्रयदोषस्य परिहाराय भट्टोजी दीक्षितेन किं कृतं? हलन्त्यम् इति सूत्रस्य आवृत्तिः कृता। भगवता पाणिनिना एकमेव हलन्त्यम् इति सूत्रं कृतमस्ति, किन्तु भट्टोजी दीक्षितेन तद् वारद्वयं कृतम्। हलन्त्यम् हलन्त्यम् इति सूत्रमस्ति। इदं सूत्रमस्ति यद् भट्टोजी दीक्षितेन आवर्तितमस्ति। तर्हि अत्र एकमेव पदमस्ति हलन्त्यम् इति प्रथमान्तं पदम्। हलन्त्यम् इति प्रथमान्तं पदम्। अत्र च षष्ठी तत्पुरुषः समासः अस्ति। कः समासः अस्ति? हलः अन्त्यम्।
हलः अन्त्यम् इति यस्य विग्रहः अस्ति। हलन्त्यम् इति प्रथमान्तं पदमस्ति। इदं च पदं समस्तमस्ति। अत्र च षष्ठी तत्पुरुषः समासः अस्ति। अतः हलन्त्यम् इत्यस्य विग्रहः भवति हलः अन्त्यम्। हलः अत्र हल्पदेन कस्य ग्रहणं? तर्हि अत्र हल्पदेन प्रत्याहारस्य ग्रहणं नास्ति। वर्णसमाम्नायस्य यद् अन्तिमं सूत्रमस्ति हल, तस्य ग्रहणम् अस्ति। वर्णसमाम्नायः अस्ति न वा? तस्य अन्तिमं सूत्रं किं? हल, तस्यैव ग्रहणम् अस्ति। तस्मात् हलः इत्यस्य अर्थः अस्ति हल सूत्रस्य, हल सूत्रस्य इत्यर्थः। पुनः इत् इति पदस्य अत्र उपदेशे जनुनासिक इत् इत्यस्मात् सूत्रात् इत् इति पदस्य अनुवृत्तिः भवति। एवं च अस्य अर्थः भवति हल सूत्रस्य अन्त्यम इत्संज्ञं भवति। हल सूत्रस्य अन्त्यम इत्संज्ञं भवति। अधुना हल सूत्रस्य ज्ञानाय कस्यापि आवश्यकता नास्ति। आदौ एव अस्माभिः 14 सूत्राणि पठितानि सन्ति। तत्र हल इति सूत्रम् अधुना अस्माभिः ज्ञातम् अस्ति। हल इति सूत्रस्य ज्ञानाय आदिरन्तेन सहेता इत्यस्य आवश्यकता नास्ति, अथवा कस्यापि सूत्रस्य आवश्यकता नास्ति। तस्मात् हल सूत्रमस्ति तद् ज्ञायते। हल सूत्रस्य अन्तिमं किमस्ति? लकारः। हल, तत्र प्रथमः वर्णः अस्ति ह, अन्तिमः वर्णः अस्ति ल। तस्मात् हल किमस्ति तदपि ज्ञायते, तस्य अन्त्यं किमस्ति तदपि ज्ञायते। तस्मात् हल इति सूत्रस्य अन्त्यं यदस्ति लकारः, तस्य इत्संज्ञा भवति। अतः अधुना अस्माभिः एकः इत् ज्ञातः अस्ति। लकारः हल सूत्रस्य लकारः इत् अस्ति। ज्ञातं न वा? एकः इत् ज्ञातः अस्ति। अधुना समेषाम् इतां ज्ञानं नास्ति, किन्तु एकः तु ज्ञातः अस्ति। 14 यत् सूत्रमस्ति हल, तस्य यः अन्तिमः वर्णः अस्ति लकारः, तस्य नाम इत् इति ज्ञातमस्ति। एकः इत् ज्ञातः अस्ति। एकः इत् ज्ञातः अस्ति चेत् अधुना इत् किम् अस्ति? तर्हि अस्माभिः वक्तुं शक्यते लकारः। हल सूत्रस्य लकारः इत् अस्ति। अतः आदिरन्तेन सहेता इत्यस्य अर्थज्ञाने का समस्या आसीत्? कः इत् अस्ति इति ज्ञानं नैव आसीत्। अधुना यदि कश्चित् पृच्छति कः इत्, तर्हि वयं वक्तुं शक्नुमः लकारः इत् अस्ति। अतः अधुना आदिरन्तेन सहेता इत्यस्य अर्थः वक्तुं शक्यते। अतः एतस्मात् परं वयम् आदिरन्तेन सहेता इति सूत्रं पठामः। किं सूत्रमस्ति?
आदि रन्त्येन आदिरन्त्येन सहेता। अत्र कति पदानि? आदिः इति प्रथमान्तं पदम्। आदिः इति प्रथमान्तं पदम्। अन्त्येन इति तृतीयान्तं पदम्। सः इति अव्ययपदम्। पुनः इता इति तृतीयान्तं पदम्। आदिः इति प्रथमान्तं पदम्, अन्त्येन इति तृतीयान्तं पदम्, सः इति अव्ययपदम्, इता इति तृतीयान्तं पदम्। अत्र एकं सूत्रमस्ति, स्वं रूपं शब्दस्य शब्दसंज्ञा। तस्मात् सूत्रात् स्वम् इत्यस्य अनुवृत्तिः भवति, तस्य षष्ठ्यन्ततया विपरिणामः क्रियते, तेन स्वस्य इत्यर्थः लभ्यते। स्वस्य। स्वं रूपं शब्दस्य शब्दसंज्ञा। पुनः मध्यगानाम् इति पदस्य अस्माभिः अत्र योजनं क्रियते। मध्यगानाम् इति पदम् अत्र अपेक्षितमस्ति, अतः तदपि अस्माभिः अत्र योज्यते। एवंच अधुना सूत्रस्य अर्थः भवति अन्त्येन इता सह आदिः मध्यगानाम् स्वस्य च संज्ञा स्यात्। अन्त्येन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। भवन्तः एकं वर्णं स्वीकुर्वन्तु, यः अन्त्यः अपि भवेत्, पुनः इत् अपि भवेत्। तेन सह कमपि आदिवर्णं स्वीकुर्वन्तु। यथा वर्णसमाम्नाय एव तत् स्वीकर्तव्यमस्ति। वर्णसमाम्नायम् अत्र लिखामः। अ इ उ न रि लृ क ए ओं ऐ औच ह य व र ट।
लण य म ङ ण न म झ भय घ ढ ध श ज ब ग ड 10 ख फ छ ठ थ च ट त व क प य श श श र पुनः हल एषः वर्णसमाम्नायः अस्ति। अत्र कः अस्ति? यः अन्त्यः अपि अस्ति, इत् अपि अस्ति। केवलं लकारः। अन्त्यः तु अयमपि अस्ति, अयमपि अस्ति, किन्तु अन्त्यः अपि भवेत्, पुनः इत् अपि भवेत्। तर्हि अस्माभिः अधुना एकमेव ज्ञातम् अस्ति, अयं लकारः अन्त्यः अपि अस्ति, पुनः इदपि अस्ति। अन्ये अपि अन्त्यवर्णाः सन्ति, किन्तु ते अधुना इत् न सन्ति। तेषाम् अधुना इत् संज्ञा सञ्जाता नास्ति। एकस्यैव वर्णस्य इत् संज्ञा सञ्जाता अस्ति, लकारस्य। तर्हि अयं लकारः अन्त्यः अपि अस्ति, पुनः इत् अपि अस्ति। तेन सह कमपि आदिवर्णं योजयन्तु। अयम् आदिवर्णः अस्ति। अत्र यदि योज्यते चेत् अल् इति भवति। अन्त्यः इत् अस्ति ला और आदिः अस्ति आ। अत्र यदि कश्चित् पृच्छति अन्त्यः इत् कः अस्ति, तर्हि वयं वदिष्यामः ला। आदिः कः अस्ति? आ। किन्तु अन्तेत सहित अन्तेन इता सह आदिः कः अस्ति, तर्हि वयं वदिष्यामः अल्। अन्तेन इता सहितः आदिः। केवलम् अन्त्यः इति प्रश्नः नास्ति। कश्चित् पृच्छति अन्त्यः कः, तर्हि अवश्यं लकारः। आदिः कः, तर्हि अकारः। अन्तेन इता सह आदिः कः? अल्। अन्तेन इता सह आदिः वक्तव्यः अस्ति। केवलम् अन्त्यः वक्तव्यः नास्ति, केवलम् आदिः वक्तव्यः नास्ति। पुत्रेण सह पिता गच्छति इति उच्यते चेत् उभौ अपि गच्छतः। अतः अन्तेन इता सह आदिः यः तं वदतु, तर्हि वयं किं वदिष्यामः? अल्। केवलं लकारं वदिष्यामः तर्हि केवलम् अन्त्यः इत् एव उक्तः अस्ति। केवलम् अकारं वदिष्यामः तर्हि आदिः एव उक्तः अस्ति। प्रश्नः आसीत् अन्तेत अन्तेन इता सह आदिः कः, तर्हि अस्माभिः किं वक्तव्यम्? अल्। तो अयम् अन्त्यः अस्ति, अयम् आदिः अस्ति, अयं, किन्तु अन्तेन इता सह आदिः अस्ति अल्। अल् अल्। तर्हि अस्माकं सूत्रं किं वदति? अन्तेन इता सह आदिः। तर्हि अन्तेन इता सह आदिः कः अस्ति? अल्। सः अल्
मध्यगानाम अकार लकारयोः मध्ये ये वर्णाः सन्ति तेषां संज्ञा भवति। तो मध्ये यदा मध्ये परिगणनं क्रियते चेत् प्रत्येकं सूत्रस्य अन्तिमस्य त्यागः कर्तव्यः। तर्हि मध्ये कः कः वर्णः अस्ति? इ उ रि लृ ए ओ ऐ औ ह य व र ल य म ग ण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प श ष स ह। अन्तिमस्य अन्तिमस्य त्यागः कर्तव्यः अस्ति। प्रतिसूत्रं यः अन्तिमः अस्ति तस्य गणना कर्तव्या नास्ति। तो मध्यगानं संज्ञा भवति पुनः स्वस्य नाम आदेः अपि संज्ञा अस्ति। नाम अयम् अल् आदि अकारस्यापि संज्ञा अस्ति। एवं च अल् प्रत्याहारः अकारात् आरभ्य हकार पर्यन्तं ये वर्णाः सन्ति तेषां समेषामपि संज्ञा अस्ति। तो अल् संज्ञा अस्ति केषाम्? अकारात् आरभ्य लकार पर्यन्तं ये वर्णाः सन्ति तेषाम्। अल् केषां संज्ञा अस्ति? समेषां न। एवं समेषां नाम केषां? संपूर्ण संसारस्य। अकारात् आरभ्य लकार पर्यन्तं ये वर्णाः सन्ति तेषां समेषाम् अल् इति संज्ञा अस्ति। एवं च यत्रापि सूत्रे अल् आगमिष्यति तत्र अल् पदेन अकारात् आरभ्य लकार पर्यन्तं ये वर्णाः सन्ति तेषां समेषामपि बोधः भविष्यति। अधुना अपि जाता नास्ति। हाँ, लकारेणैव अधुना प्रत्याहारः भविष्यन्ति। तथैव केनचित् किं कृतम्? अन्त्यः इत्यस्ति ला आदि वर्णपदेन हल् इत्यस्य ग्रहणं कृतं। कस्य ग्रहणं कृतं? हल्। तो अन्त्यः इत् कः अस्ति? ला। आदिः कः अस्ति? हा। अन्तेन इता सह आदिः कः अस्ति? हल्। अयं हल् मध्ये हकार लकारयोः मध्ये वर्णाः सन्ति। या वा रा ला या म ङ ण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प स ष स ह। एतेषां वर्णानां संज्ञा अस्ति। पुनः आदि हकारस्यापि संज्ञा अस्ति। तर्हि यथा वृद्धि केषां संज्ञा? तर्हि अस्माभिः किम् उच्यते? आ ऐ औ। तर्हि हल् इति केषां संज्ञा? लकार पर्यन्तं ये वर्णाः सन्ति तेषां हल् इति संज्ञा। तत्र कहानि तर्हि हल् इत्यनेन कस्य हाँ हा लः तर्हि किमर्थं कृतं? संज्ञाकरणं किमर्थं कृतं? ज्ञातम्? तथैव केनचित् आदिपदेन वा इत्यस्य ग्रहणं कृतं। तर्हि किं भवति? बल्। अयं बकारः कुत्र अस्ति? अत्र अस्ति। तर्हि अन्त्यः इत् कः अस्ति? ला। आदिः कः अस्ति? वा। अन्तेन इता सह आदिः कः अस्ति? बल्। अयं बल् बकार लकारयोः मध्ये वर्णाः सन्ति। रा ला या म ग ण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प श
शा शा सा हा एतेषां संज्ञा भवति, पुनः बकारस्यापि संज्ञा भवति। ज्ञातम्? आगच्छति लोपः तस्य लोपः हाँ तद् वदिष्यामः। अधुना केनचित् सकारस्य ग्रहणं कृतं तर्हि किं भवति? शल्। अन्त्यः इति कः अस्ति? ला। आदिः कः अस्ति? सा। अन्तेन इता सह आदिः कः अस्ति? शल्। सः शल् मध्ये ये वर्णाः सन्ति शकार लकारयोः मध्ये के वर्णाः? शा सा हा। एतेषां संज्ञा अस्ति, पुनः शकारस्यापि संज्ञा अस्ति। अतः शल् इति चतुर्णां वर्णानां संज्ञा भवति। शा शा सा हा। अतः यत्रापि चतुर्णां वर्णानां विषये किमपि वक्तव्यम् अस्ति तत्र शल् इति वदन्ति। केनचित् झल् इति उक्तं। किम् उक्तम्? अयम् आदि अस्ति न वा? झ। तर्हि अत्र अन्त्यः इति कः अस्ति? ला। आदिः कः अस्ति? अन्तेन इता सह आदिः कः अस्ति? झल्। अयं झल् झा ला। अनयोर्मध्ये वर्णाः सन्ति। के वर्णाः सन्ति? भा घ ढ धा ज घ ढ धा जा वा ग ड दा खा फा छा ठ था च ट ता का पा शा शा सा हा। पुनः आदि स्वस्य नाम आदि भकारस्यापि संज्ञा भवति। स्वस्य च इत्यस्य अर्थः लिखितुं शक्यते आदेः च। मध्यगानाम् आदेः च संज्ञा भवति। अतः भवन्तः लकारेण सह कमपि एकं वर्णं योजयन्तु, तेन आदि अन्त अनयोर्मध्ये वर्णाः भविष्यन्ति, तेषां सह शब्दः बोधकः भविष्यति। हाँ स्वीकरोतु। पाणिनीय व्याकरणे उपयोगः न भविष्यति, किन्तु वक्तुं तु शक्नोति। पाणिनीय व्याकरणे आचार्येण येषां प्रयोगः कृतः अस्ति, हल् इत्यस्य प्रयोगः कृतः, तदधुना ज्ञातुं शक्यते हल् इत्यस्य कः अर्थः। वल् इत्यस्य प्रयोगः कृतः, तदधुना ज्ञातुं शक्यते। झल् इत्यस्य प्रयोगः कृतः, तदधुना ज्ञातुं शक्यते। शल् इत्यस्य प्रयोगः कृतः, तदधुना ज्ञातुं शक्यते। रल् इत्यस्य प्रयोगः कृतः, तदधुना ज्ञातुं शक्यते। अधुना भवान् वदति कल्, तर्हि कल् इत्यस्य प्रयोगः कृतः नास्ति, किन्तु वदति चेत् कल् इत्यस्य कः अर्थः भविष्यति, तर्हि भवान् वक्तुं शक्नोति पा सा शा सा हा और का। एवं वक्तुं तु शक्यते। अतः अधुना भवद्भिः एवं वक्तव्यम्। यदि कश्चित् पृच्छति गुणः केषां संज्ञा, गुणः केषां संज्ञा, तर्हि भवन्तः किं वदिष्यन्ति? तर्हि अकारस्य एकारस्य ओकारस्य ओकार
रस्य च अकारस्य एकारस्य ओकारस्य च गुण संज्ञा अस्ति, गुणः संज्ञा अस्ति। गुणः केषां संज्ञा? तर्हि अकारस्य ऐकारस्य औकारस्य च गुणः इति संज्ञा अस्ति। समस्तं वदिष्यति चेत् रौकाराणाम् एवं वक्तुं शक्नोति। अकारैकारौकाराणां गुणः संज्ञा अस्ति। संधिकृता समासकृता बहुवचनस्य प्रयोगः कृतः। तथैव अधुना कश्चित् पृच्छति सल केषां संज्ञा? सल तर्हि किं वदिष्यन्ति? एवं वदिष्यामः। सस्य शस्य सस्य हस्य च एतेषां सल इति संज्ञा अस्ति। शस्य शस्य सस्य हस्य च शल इति संज्ञा अस्ति। अतः यस्मिन् कस्मिन् अपि सूत्रे अधुना शल आगच्छति चेत् तत्र एतेषां चतुर्णां वर्णानां बोधः भविष्यति। समस्तं वदिष्यन्ति चेत् किं वदिष्यन्ति? स श स हा नाम। ठीक है। अधुना किन्तु इतोपि परिष्कृतं भवान् वक्तुं शक्नोति। तर्हि एवं वक्तव्यम्। सादि लांत समुदाय घटकानां वर्णानां। शादि लांत समुदाय घटकानां वर्णानां सल संज्ञा भवति। शादि लांत समुदाय घटकानां वर्णानां शल संज्ञा भवति। यथा अस्माकम् एकः समुदायः अस्ति। वयं समुदायस्य यः अवयवः भवति सः घटकः इति उच्यते। अस्माकं समुदायः अस्ति, तस्य घटकः अहमपि अस्मि, वयं सर्वेपि घटकाः। समूहस्य वयं सर्वेपि घटकाः सन्ति। तर्हि सादिलान्त समुदायः कः अस्ति? इतः आरभ्य अत्र पर्यन्तम् अयं सादिलान्त समुदायः अस्ति। अस्य घटकः कः कः अस्ति? सा शा सा हा। तथैव अल् इति केषां संज्ञा? तर्हि वयं किं वदिष्यामः? अकारादि लान्त समुदाय घटकानां वर्णानाम्। एकां पङ्क्तिं लिखन्तु, तथैव सर्वत्र लेखनीयमस्ति। अकारादि लान्त समुदाय घटकानाम्। अकारादि लान्त समुदायः कः अस्ति? इतः आरभ्य अत्र पर्यन्तं यः समुदायः
सः अकारादि लान्त समुदायः। अस्मिन् अस्य समुदायस्य घटकाः के सन्ति? आ इ उ रि लृ ए ओ ऐ औ ह य व र ल य म ग ण न झ भ ख ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प श ष स ह। एते घटकाः सन्ति। एतेषां समेषामपि अल् इति संज्ञा अस्ति। एकमेकं वदिष्यति चेत् किञ्चित् सर्वं वक्तव्यं भविष्यति। अस्य अकारस्य इकारस्य उकारस्य ऋकारस्य लृकारस्य एकारस्य ओकारस्य ऐकारस्य औकारस्य हकारस्य यकारस्य बकारस्य और हस्य च अल् इति संज्ञा अस्ति। इदं वदिष्यति चेत् इदं तस्यैव परिष्कृतं रूपमस्ति। अकारादि लान्त समुदाय घटकानां वर्णानाम् अल् इति संज्ञा भवति। संज्ञा भवति चेत् किं भवति? यथा मम संज्ञा का अस्ति? नीरजः। तर्हि नीरजः इति उच्यते चेत् तेन शब्देन अस्य शरीरस्य बोधः भवति। तथैव एतेषां समेषां आ इ उ इत्यादि वर्णानाम् अल् इति संज्ञा अस्ति। तस्मात् यत्र अल् इति पदस्य प्रयोगः भविष्यति तत्र अल् पदेन आ इ उ रि लृ इत्यादीनां वर्णानां बोधः भविष्यति। ज्ञातम्? तर्हि अधुना हल् प्रत्याहारः ज्ञातः अस्ति न वा? अधुना यदि कश्चित् पृच्छति हल् इत्यस्य कः अर्थः, तर्हि वयं वदिष्यामः हा या वा रा ला या मा ङा ङा ना झा भा घा ढ धा जा ब ग ड द खा फा छा ठ था च ट ता का प श श स पुनः ह। हल् इत्यस्य अर्थः अस्ति एते वर्णाः। हल् इति हादि लान्त समुदाय घटकानां वर्णानां संज्ञा अस्ति। हादि लान्त समुदाय घटकाः वर्णाः के सन्ति? ह य व र ल य म ङ ण न झ भ घ ढ ध ज ब ग ड द ख फ छ ठ थ च ट त क प श ष स ह। एतेषां हल् संज्ञा अस्ति। हाँ अस्ति, तेन कः क्लेशः? तत्र नास्ति इति समस्या तु नास्ति, वारद्वयम् अस्ति। कश्चित् जनः वारद्वयम् आगच्छति चेत् क्लेशः न भवति, नैव आगच्छति चेत् क्लेशः न आगच्छति। यदि तथा कृतं स्यात् चेत् भवेत्, स्वीकुर्मः। एकः विषयः एकवारं पठितः, वारद्वयं पठितः चेत् क्लेशः नास्ति, नैव पठितः चेत् क्लेशः। एवं स्थितिः अस्ति। तर्हि अधुना एकः इत् ज्ञातः अस्ति ला।
हल पदस्य कः अर्थः इदमपि अधुना ज्ञातमस्ति। एवं च अधुना हलन्त्यमिति सूत्रस्य अर्थज्ञाने यः क्लेशः आसीत्, हल इत्यस्य कः अर्थः इति ज्ञानं नैव आसीत्, तद् ज्ञानम् अधुना सम्पन्नम् अस्ति। अतः अधुना हलन्त्यम् इति सूत्रस्य अर्थः कर्तुं शक्यते। वर्णसमाम्नाय विषये महाभाष्ये एकम् आह्निकम् एव अस्ति, सर्वोऽपि विचारः अस्ति। अयं क्रमः कुतः का पा पा का इति किमर्थं नोक्तम्, भारद्वयं हकारः किमर्थं तत्र अस्ति, द्वितीये आह्निके, द्वितीय महाभाष्यस्य प्रथमम् आह्निकम् अस्ति पस्पशाह्निकं, द्वितीयम् आह्निकम् अस्ति प्रत्याहाराह्निकं। तत्र 14 सूत्राणाम् उपरि विचारः अस्ति, सर्वोऽपि विचारः विस्तरेण अस्ति, किन्तु तदधुना अत्र अस्मिन् वर्गे पाठितुं न शक्यते। तदर्थमेव अन्यथा अस्माकं सम्पूर्ण सेमिस्टर् गमिष्यति। प्रतिवर्णं विचारः अस्ति। आ इ उ इति किमर्थम् उक्तम्, इ आ उ इति किमर्थं नोक्तं, सर्वम् अयं क्रमः कुतः न आदृतः, अयं क्रमः कुतः न आदृतः, अयुण् इत्यत्रापि णकारः अस्ति, लण् इत्यत्रापि णकारः अस्ति, भारद्वयं णकारः किमर्थं, भारद्वयं हकारः किमर्थं, सर्वः अपि विचारः अस्ति। किन्तु तदधुना अत्र नापेक्षितम्। एवं तर्हि अधुना हल् पदस्य अर्थः ज्ञातः न वा? ज्ञातः अस्ति। अधुना हलन्त्यम् इति सूत्रं पठितुं शक्यते। हलन्त्यम् अत्र हल् इति प्रथमान्तं पदम्, अन्त्यम् इति प्रथमान्तं पदम्, हल् इति प्रथमान्तं पदम्, अन्त्यम् इति प्रथमान्तं पदम्, उपदेशे जनुनासिक इत्यस्मात् सूत्रात् उपदेशे इति सप्तम्यन्तं पदम् अनुवर्तते, इत् इति प्रथमान्तं पदम् अनुवर्तते, एवं च सूत्रस्य कः अर्थः भवति, उपदेशे अन्त्यं हल् इत्संज्ञं स्यात्। उपदेशे अन्त्यं हल् इत्संज्ञं स्यात्।
उपदेशः इत्यस्य कः अर्थः? तर्हि एका कारिका प्रसिद्धा अस्ति, धातु सूत्र गणोणादि वाक्यलिंगानुशासनम आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। लघुकौमुदी अस्ति कस्यापि पार्श्वे। सिद्धांत कौमुद्यां कुत्र दत्ता अस्ति? हाँ, नव पृष्ठ संख्या अस्ति 9। धातु सूत्र गणोणादि वाक्यलिंगानुशासनम आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। धातु सूत्र गणोणादि वाक्य लिंगानुशासनम आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। धातु सूत्र गणोणादि वाक्यलिंगानुशासनम आगम प्रत्ययादेशाः उपदेशाः प्रकीर्तिताः। उपदेशः कः भवति तर्हि वक्तव्यं भवद्भिः। धातुः उपदेशः भवति, सूत्रम् उपदेशः भवति, गणः उपदेशः भवति, उणादिः उपदेशः भवति, वाक्यं नाम वार्तिकं, वार्तिकम् उपदेशः भवति, आगमः उपदेशः भवति, प्रत्ययः उपदेशः भवति, आदेशः च उपदेशः भवति। एवं च उपदेशे अधुना भवान् वक्तुं शक्नोति धातौ धातौ अन्त्यं हल इत्संज्ञं स्यात्। धातौ स्यात्। भवान् एवमपि वक्तुं शक्नोति धातोः अन्त्यं हल इत्संज्ञं स्यात्। धातोः अन्त्यं हल, यथा एकः धातुः अस्ति क्रिय, अयं धातुः अस्ति क्रिय, अस्य अन्त्यः हल यहाँ अस्ति न वा, तस्य संज्ञा भवति। सूत्रे अन्त्यं हल इत्संज्ञं स्यात्, अर्थात सूत्रस्य अन्त्यं हल इत्संज्ञं स्यात्। यथा सूत्रं किम् अस्ति? आ इ उण्, आ इ उण् इति सूत्रम् अस्ति न वा? अस्य अन्त्यं हल किम् अस्ति? णात्, सः इत् भवति। एवमेव सूत्रं किम् अस्ति? रि लृक्, तस्य अन्त्यं हल किम् अस्ति? तस्य संज्ञा भवति। एवमेव सूत्रं किम् अस्ति? ए ओङ्, सूत्रं पदेन अत्र वर्णसमाम्नायः विवक्षितः अस्ति। माहेश्वर सूत्राणि विवक्षितानि सन्ति, तदपि अस्ति, किन्तु तत्र संज्ञायाः प्रयोजनं नास्ति। अतः
सूत्रम किमस्ति आ इ उण तस्य अन्त्यम हल किमस्ति सः इत भवति। पुनः सूत्रम किमस्ति रि लृक् तस्य अन्त्यम किमस्ति सः इत भवति। तृतीयं सूत्रम किमस्ति ए ओं तस्य अन्त्यम हल किमस्ति सः इत भवति। चतुर्थं सूत्रम किमस्ति ऐ औच तस्य अन्त्यम हल किमस्ति सः इत भवति। पंचमं सूत्रम किम हयवरट् तस्य अन्त्यम हल किम तस्य इत संज्ञा भवति। षष्ठं सूत्रम दण् तस्य अन्त्यम हल सः इत भवति। सप्तमं सूत्रम यमगणनम तस्य अन्त्यम हल सः इत भवति। अष्टमं सूत्रम तस्य अन्त्यम हल सः इत भवति। नवमं सूत्रम तस्य अन्त्यम हल सः इत भवति। दशमं सूत्रम तस्य अन्त्यम हल सः इत अस्ति। एकादशं सूत्रम तस्य अन्त्यम हल सः इत भवति। द्वादशं सूत्रम तस्य अन्त्यम हल सः इत भवति। त्रयोदशं सूत्रम तस्य अन्त्यम हल सः इत भवति। और चतुर्दशं सूत्रम हल तस्य अन्त्यम हल लकारः तस्य इत संज्ञा पूर्वमेव संजाता अस्ति। तर्हि किमुक्तम् आसीत् एषाम् अन्त्या इतः चतुर्दश सूत्राणाम् अन्तिमः वर्णः इत संज्ञा अस्ति। केन सूत्रेण इत संज्ञा तर्हि हलन्त्यम् इति सूत्रेण इत संज्ञा भवति। कारणं हलन्त्यम् इति सूत्रस्य अर्थः अस्ति उपदेशे अन्त्यं हल इत संज्ञं स्यात्। उपदेश पदेन सूत्रस्य ग्रहणं कर्तुं शक्यते। तस्मात् सूत्रस्य अन्त्यं हल इत संज्ञं भवति। एतानि चतुर्दश सूत्राणि सन्ति न वा? प्रतिसूत्रम् अन्त्यः हल अस्ति तस्य इत संज्ञा भवति। एवं स्थिति अस्ति। तर्हि भट्टोजी दीक्षितस्य हलन्त्यम् इति सूत्रं पठितं। तस्य अर्थः कः अस्ति? हल सूत्रस्य अन्त्यम् इत्संज्ञं भवति। हल सूत्रपदेन चतुर्दश सूत्रस्य वर्णसमाम्नायस्य चतुर्दश सूत्रस्य ग्रहणं कर्तव्यमस्ति। तस्य अन्त्यः हल अस्ति लकारः तस्य इत संज्ञा भवति। तेन आदिरन्तेन सहेता इति सूत्रस्य बोधा भवति। ततश्च हल प्रत्याहारस्य सिद्धिः भवति। तेन हलन्त्यम् इति सूत्रस्य अर्थबोधः सम्पन्नः। अधुना चतुर्दश वर्णाः इत्संज्ञकाः सन्ति इति अस्माभिः ज्ञातं न वा? आ इ उण इत्यत्र नकारः इत्संज्ञः अस्ति। रि लृक् इत्यत्र ककारः इत्संज्ञः अस्ति। ए ओङ् इत्यत्र ङकारः इत्संज्ञः अस्ति। चतुर्दश इत्संज्ञकाः वर्णाः ज्ञाताः सन्ति। एवं च तैः वर्णैः अधुना प्रत्याहारस्य निर्माणं कर्तुं शक्यते। अधुना पुनः वर्णसमाम्नायं लिखामः। आ इ उ ण रि लृ क ए ओं
य व र ट लण य म ङ ण नम झ भ य घ ढ ध श ज ब ग ड दस ख फ छ ठ थ च ट त व क प य श श स र हल। अधुना अयम इत अस्ति न वा अण तर्हि अन्त्यः इत मया स्वीकृतम् अण आदिवर्णेन अकारस्य ग्रहणं कृतं तर्हि अण् इति सिद्धं। तर्हि अन्त्यः इत कः अस्ति अण तत्सहितः आदिः कः अस्ति अकारः तत्सहितः आदिः अण् अन्त्यः इत अण आदिः आ अन्तेन इता सह आदिः अण् है। आप लोग एक लिख लीजिए ऐसे अन्त्येत सहितादि ऐसा एक साथ हम ऐसा बोलते हैं ना अन्तेन इता सह आदि। अधुना वदिष्यामः अन्तेत सहितादि अन्तेत अयम तत्सह आदि अण् अन्तेन इता सह आदि इत्यस्य समासं कृत्वा किं वदिष्यामः अन्तेत सहितादिः। तर्हि अन्त्यः कः अस्ति अण आदिः कः अस्ति अन्तेन इता सह आदिः कः अस्ति अन्तेत सहितादिः कः अस्ति अण् अन्तेत सहितादिः अण्। सह अण् केषां संज्ञा भवति अकारादीर्णान्त समुदाय घटकानाम्। अकारादीर्णान्त समुदाय घटकाः के सन्ति आ इ उ एतेषां त्रयाणां अण् केषां संज्ञा अकारादीर्णान्त समुदाय घटकानां संज्ञा। अकारादीर्णान्त समुदाय घटकाः के आ इ उ। कश्चित् एवं वक्तुं शक्नोति अत्रापि न अस्ति अतः तदपि संभवति। अतः अण् आ इ उ रि लृ ए ओ ऐ औ ह य व र ल। अतः अण् इति पदेन त्रयाणामपि बोधः भवति चतुर्दश वर्णानामपि बोधः भवति भिन्न भिन्न स्थले। तो अण् इति अकारादि णान्त समुदाय घटकानां वर्णानां संज्ञा।
अकारादीनांत समुदाय घटकाः वर्णाः के तर्हि अकारः इकारः उकारः अथवा अकारः इकारः उकारः ऋकारः लृकारः एकारः ओकारः ऐकारः औकारः हकारः यकारः वकारः रेफः लकारः। ठीक है, वो नहीं समझ सकते हो अभी, जैसे हल क्या है नहीं समझ सकते तो समझे कि नहीं हो, उसी तरह से वो भी समझ में आएगा। ठीक, समझाएंगे ना। सब अपने से तो समझ नहीं जा सकता है, अपने से समझ जाएंगे तो फिर पढ़ाने वाले की पुस्तक की कुछ जरूरत नहीं पड़ेगी। तो इसलिए सब समझाया जाएगा भाई, जो नहीं समझोगे वो समझाएंगे, हैं? बता दिया जाएगा कि ये ऐसी व्यवस्था है इसलिए ऐसे ऐसे समझना। ठीक, संदेह तो होते ही है ना सब जगह, अतएव तस्य तात्पर्यं वक्तव्यं भवति, कारणं वक्तव्यं भवति, सर्वमपि उच्यते। समय से आना होगा, लेकिन आज फिर लेट आए हो पुनः विलंबेन आगतः अस्ति। पुनः एकस्मिन् दिने आगच्छति परस्मिन् दिने नागच्छति एवं न कर्तव्यम्। हम तो एकः अपि छात्रः आगमिष्यति चेत् पाठयिष्यामि, नैव आगमिष्यति चेत् यन्त्रं दृष्ट्वा पाठयिष्यामि किन्तु मया तु पाठ्यते। एवं अधुना केनचित् अन्तेत पदेन ककारस्य ग्रहणं कृतं। का आदिपदेन अकारस्य ग्रहणं कृतं तर्हि किं जातम्? अक्। तर्हि अन्त्यः इत् कः अस्ति? का। ककारस्य इत् संज्ञा अस्ति न वा? प्रतिसूत्रम् अन्त्यवर्णस्य इत् संज्ञा अस्ति, तस्मात् अन्त्यः इत् कः अस्ति? का। आदिः कः अस्ति? आ। अन्तेत सहित आदिः कः अस्ति? अक्। सः अक् अकारादि कांत समुदाय घटकानां वर्णानां संज्ञा अस्ति। अकारादि कांत समुदाय घटकाः वर्णाः के सन्ति? आ, ई, उ, रि, लृ, एतेषां संज्ञा अस्ति। तस्मात् यत्र कुत्रापि अक् इति शब्दः समागमिष्यति तत्र अक् इति पदेन एतेषां पंचवर्णानां ग्रहणं कर्तव्यम्। यथा अकः सवर्णे दीर्घः अग्रे सूत्राणि आगमिष्यन्ति। अन्त्यः इत् आदि अस्ति, अन्त्यः इत् अस्ति का। आदिवर्णेन केनचित् जनेन इकारस्य ग्रहणं कृतं तर्हि इक् इति जातम्। आदिवर्णेन कस्य ग्रहणं कर्तव्यम् इति वक्तुः इच्छाधीनम् अस्ति। सूत्रे अपि सः आदिः एव भवेत् इति विवक्षितं नास्ति। आदिवर्णं भवन्तः वदन्तु, अन्त्यः इत् निर्दिष्टः अस्ति तर्हि इकारः स्वीकृतः, अयम् आदिपदेन स्वीकृतः, तर्हि किं जातम्? इक्। तर्हि अन्त्यः इत् कः अस्ति? का। आदिः कः अस्ति? इ। अन्तेत सहित आदिः कः अस्ति? इक्। सः इक् इकारादि कांत समुदाय घटकानां वर्णानां संज्ञा। इकारादि कांत समुदाय घटकाः वर्णाः के सन्ति? इ, उ, रि, लृ। अतः अधुना यस्मिन् सूत्रे इक् आगच्छति तत्र इक् वर्णसमाम्नायं पश्यन्तु, इकारात् आरभ्य ककार पर्यन्तं गच्छन्तु। तर्हि इ, उ, रि, लृ। मध्ये अयं यः नकारः अस्ति, ककारः अस्ति, तस्य च ग्रहणं न कर्तव्यम्।
तत् केवलं चिह्न मात्रमस्ति। ठीक है। अधुना केनचित् अन्त इत् पदेन अथ चकारः अस्ति, अन्त्यः इत् च अस्ति न वा? आदिपदेन अकारस्य ग्रहणं कृतं तर्हि अच् इति जातम्, अच्। तर्हि अन्त्यः इति कः अस्ति? च। आदिः कः अस्ति? अ। अन्तेत सहितादिः कः? अच्। सः अच् अकारादि चांत समुदाय घटकानां वर्णानां संज्ञा। अच् केषां संज्ञा अस्ति? अकारादि चांत समुदाय घटकानां वर्णानां संज्ञा। अकारादि चांद समुदाय घटकाः वर्णाः के सन्ति? तर्हि आ, ई, उ, री, लृ, ए, ओ, ऐ, औ। एते वर्णाः सन्ति न वा? आ, ई, उ, री, लृ, ए, ओ, ऐ, औ। तर्हि यदा कश्चित् पृच्छति अचिति केषां संज्ञा, तर्हि वक्तव्यम् अकारादि चान्त समुदाय घटकानां वर्णानां संज्ञा। पुनः सः पृच्छति अकारादि चान्त समुदाय घटकाः वर्णाः के, तर्हि वक्तव्यम् आ, ई, उ, री, लृ, ए, ओ, ऐ, औ। ठीक है। एवं स्थिति अस्ति। एवमेव समेषां प्रत्याहाराणां विषये भवद्भिः चिन्तनीयमस्ति। अयं सकारः, शकारः अन्त्यः इति अस्ति न वा? सः स्वीकृतः, स। आदिपदेन आ इति स्वीकृतं, तर्हि अस्। तर्हि अन्त्यः इति कः अस्ति? आदिः कः अस्ति? आ। अयम् अस् केषां संज्ञा? तर्हि अकारादि शांत समुदाय घटकानां वर्णानां संज्ञा। वो लिख के अभ्यास कर लीजिए बोलने का। कुछ पहले अकारादि शांत समुदाय घटकानां वर्णानां संज्ञा एक लिखे हैं ना, तथैव वर्णः परिवर्तनीयः अस्ति। अकारादि शांत समुदाय घटकाः वर्णाः के, तर्हि स्वीकुर्वन्तु। आ, ई, उ, री, लृ, ए, ओ, ऐ, औ, आ, या, वा, रा, ला, या, मा, रा, ना, झा, भ, घ, ढ, धा, जा, ब, गा, ड, दा, एतेषां वर्णानां संज्ञा।
ठीक है। अधुना 15 क्षणात्मकः विरामः, जलादिकं पीत्वा आगच्छन्तु।